وۄنۍ چھُ پوشہِ پوٗزا حظ ماجہِ بٲگۍ حظ۔ بیٖجے سب विरोजुला कतिरसो या सप्त सप्ते धृते सप्तषे प्रणितांग कजयुगा या सप्तलोका त्रहत काश्मीर प्रवृश मादिनगरे प्रेत्यं पीठे सीता देवे संपत् संयुता भगवते सुशारिका पातुना। ओम त्रै पोषण पर रनिंग मज अत रुकुन कहें आहुति त्रो तो सर पोस्ट। ओम जय भगवते विद्यवासिने कैलासवासिने शमशानवासिने हिमकारिणे कालायिने कात्यायिने हिमगरनित्ये कुमार माता गोविंद भगिने शक्तिकंठ कंठाभरणे अष्टादशभुजे भुजंग मंगलय कुमंडते कूर्य हराभरणे आच खड्ग त्रिशूल डमर मुद्गर चकसः कलशः शरः चापः वराः बाह्यः पाशः पुस्तकः कपालः खड्वाङ्गः गदाः मुसलः तोमोरचक्रहस्ते कृपापरे प्रभूत विधिवायुधे चंडे के चंडघंटे करातिविषे ब्राह्मणे रुद्रायणे नारायणे ब्रह्मचारिणे दित्तोपवेदायिने वेदमाता गायत्रे सावित्रे सरस्वत्यै सर्वाधारे सर्वेश्वर्ये विश्वेश्वर्ये विश्वकर्णे समाधित विदशांतमन्ये चिंतमने चिंतमणि स्वरूपे कौवे शिवे निराश्रिये निरापादिमये निरामयपदे ब्रह्म विष्णु महेश्वर मत्ये मोहिने तोषिणे मय भयंकर बैनाशिनी मय भयंकर बैनाशिनी मय भयंकर बैनाशिनी द्वितीय सप्त प्रथमने काल काला किनकर मथिने काला किंग शिकने कालरात्रि आज नित्य हंसथे योगरते योग वर्षण मितिहे भक्तवत्सले सुप्रीकरणे दुर्घे दुर्जे हरिणे शरणे कर्मां दयां कर्मां कृपां सुशार की शरण तमय दासी दया करो रणम रोगम भयम शोकम रपनाशी सतरम प्रतिमनाशिग्रासीना मा चक्रो प्रशोधिता पीठे श्री शलारोपाम शारिकां प्रणमाम आमाच तो कामाच चंडगंडी टंगधारणी तारा च पार्वती चैत यः दक्षिणी शारिका काष्ठां शांते नयाशु जनसे पापम रक्त मथेन निराकरोषे कायम निशेषे चापनिशे भाग्यपूरे प्रगीय सत्ताकुल शारिकां कौशं अम्बेश्वरी योगदात परेषु शारिके नमस्ते पाहि मां शरणागतम्। कामे कामः किमानां पूर्णे पूर्ण तापदे सुशार्के नमस्ते पाहि मां शरणागतम्। चामुंडे कोटकंद पलवा वने विषमोहिने सुशार्के नमस्ते पाहि मां शरणागतम्। टंगडारणी श्रुतनाम तुलेशे धे खड़गिनी सुशार्के शरणहितं वैदासी करो। तारे निसर्ग गर्भीर भवसागर ताने सुशार्के नमस्ते पाहि मां शरणागतम्। पार्वती त्रिगत माता हिमे मेवे दिश पावने सुशार्के नमस्ते पाहि मां शरणागतम्। यखने पृष्ठा सिद्धनाम धायने देव पूजते सुशार्के नमस्ते पाहि मां शरणागतम्। शतादश बले मिंतम भर्म काशने शिरे सुशार्के नमस्ते पाहि मां शरणागतम्। कलाने दित कला निते के क्रोट कूट लो जलवे श्री नमस्ते वायुमां शरणागत श्री जगत माता नातुम नातुम सुरेश्वरी प्रीतां पादयोः रतितोत्र पुष्प समर्प्यं नमे रश्मियं वद्मियं बहुमूलमिदं प्रभुः संसार गुरहरं भक्ति भक्ति महाधनम। यदि मीलं त युक्तिः विश्वमूर्ति मूलते क्षमतां तां विष्टां फलोधार कलम वले शिवा भजे दुर्गा वतो युवा ध्येया श्रीचक्र सर्वदा वृतिः सर्वत्र सर्वदा देवे पातु मां शारिकां परां। धनं पात्र सुता धारा अनुग्रह युतं मामकं तस्मिन् शिव पातनु वाम देवो सदाचरे। महाराज नवीद प्रेपन कर त्रे थाल अनु मरा अख थाल अनु मरा बाज़ाब्तह सिन वुन हेत सोरे हेत यह रोनमुत हवन खतर। बेस थालस मज गो खाली बतहन, त्रेमिस थालस मज गो बोग माजि बगुन खारन खतर। त्रेनवे थाल वातने तो करियो मरा वह अतस अकि थाल मज कड़ियो मरा तुम ोट खितर पाल बे ोट यह थो अकिस साइडस मज यूत सारी सिन त्रोस खिरहन त्रोस पिंटन त्रोस सारे जायन तो करियो रटियो अत के नबी थालस करियो थपहन। सावित्रा ने सावित्री से देवता सुवेता प्रश्नो विश्वो ब्राह्मणे पुष्पे हस्ताये आद्ये गणपते कुमारे श्रिये सरस्वती लक्ष्मी विष्कर्णे द्वादशभ्यां प्रजापते ब्राह्मण कलश देवताभ्यां ब्रह्म महेश्वर महेश्वर देवताभ्यां सूत्रवरे सांचराय रथपते नारायणे दुर्गाय त्र्यंबकाय वर्णाय एक पुरुषाय अंतगण देवताभ्यां पितृगण देवताभ्यां भगवते वासुदेवाय श्रीकृष्णाय प्रसन्नाय अन्न रुद्राय सत्याय पुरुषाय अच्युताय माधवाय गोविंदाय सहस्राय विश्वे लक्ष्मी सहिताय नारायण भगवते भवाय देवाय शर्वाय देवाय रुद्राय देवाय पशुपति देवाय उग्राय देवाय भीमाय देवाय ईशान देवाय महादेवाय पार्वती सती परमेश्वराय विनायकाय एकदंतराय कृष्णप्रकालाय गजानारायण लंबुदराय बालचंद्राय हेरंबाय आखुरनाथाय विदेशानाय विधिभिख्याय बलबा सहिताय श्री महागणेश्वराय भगवते क्लीं काम कुमारे पुष्पमुख्यां मूर्वाहनाय पार्वती नंदाय सेनाधिपतिये कुमाराय भगवते हीमां सासूर्याय सता शिवाय अनाशिवाय एक शिवाय नीला शिवाय प्रतीक देवताय तेजरूपाय परमात्माय साराय प्रभासायताय आदिव्याम भगवते आमाय कमा चंडघंटे ताराय टंगडानी ताराय पार्वती यखनी श्री शारिका भगवती श्री शारदा भगवती श्री महाराज्ञा भगवती ज्वाला भगवती वृड़ा भगवती वखरुपति वत्सा भगवती गंगा भगवती यमुना भगवती कालिका भगवती सदलक्ष्मी महालक्ष्मी महात्रपोर सुंदरी भगवती सहस्रमे देवे भवानी अभयकर खेम करनी भगवती खेम करनी भगवती सर्वश्रुतधारणिते इतराष्ट्र दितिपदे अंशुर भैरवाय इंद्राय वज्रस्थाय अग्न्याय शक्त्यस्थाय यमाय दंडस्थाय नेत्राय खड्गस्थाय वर्णाय पाशस्थाय वामाय दृष्टाय कुर्वाय गदाहस्ताय ईशान त्रिशूलहस्ताय ब्रह्माणे पद्महस्ताय विष्णुवे चक्रहस्ताय अनंत देभ्यो तिष्ठभ्या कुलनाग देवताभ्या अनंत दितिभ्या करो करुणाचंद्र मोभ्या कुमार भूम्याभ्या विष्णु दितिभ्या कर्णो चंद्रभ्या कुमार भूमाभ्या विष्णु भद्राभ्याम इंद्र बृहस्पति देवता सरस्वती शुक्र प्रजापते शनिचराय गणपति राहु रुद्रकेताय ब्रह्मा ध्रुवाय अनंताय गदास्ताय ब्राह्मणे कुमाराय ध्रुवाय अनंताय हरे लक्ष्मी कमलाय खेवाभ्या पंच चतुर्वाभ्याम वारस्ताय याग देवताभ्याम ब्रह्म देवताभ्याम मातृ गौरी देवताभ्याम मातृ ललिता देव मातृ दुर्गा क्षेत्र गणेश्वर देवताभ्याम राका देवताभ्याम त्रिका देवताभ्याम शनिवाल देवताभ्याम यामा देवताम रुराय देवताम वर्णाय देवताम बृहस्पति देवताम ओम भू देवताम ओम भुवा देवताम ओम स्वा देवताभ्याम ओम भू भवा स्वा देवताभ्याम अखंड ब्रह्मांड देवताभ्याम धर्माय नमः उपधर्माय नमः महागायत्रे सावित्रे सरस्वती हरकाद्यो वटकाद्यो अन्नम अमृतम देवम। क्षीरां क्षीरौ ददो मथानम् अन्नम् अमृतरूपं नैवेद्यं प्रतिग्रहणं शान्ताकारं भूषणं पद्माभश्रेषं विश्वातारं कक्षं मेघवर्णं स्वागं लक्ष्मीकान्तं कमलयनं योगविज्ञानगम्यं वन्दे विष्णु बपयं सर्वलोकै एकनाथं। माता भुवनी च पिता भुवनी बन्धु भुवनी च गुरु भुवनी विद्या भुवनी ऋण भुवनी यतु यतु यान तु भुवनी। गुरु ब्रह्मा गुरु विष्णु गुरु साक्षात् महेश्वर गुरुवी जगत् सर्वं तस्मै श्री गुरुवे नमः। ओम तत्सत ब्रह्मादि तावत मासे मास पक्ष तिथि वार का नाम लेकर पढ़े। आत्म वही कार्योपहार निवारणार्थम ओम नित्यम अग्नि पंचयांग अग्नि योष्ण अग्नि इंद्र शिवा पार्वती देवताभ्याम नैवेद्यम निवेदयामि नमः इत्यामि नैवेद्यम निवेदयामि। जो आप रखो जो कटोरी में रखे हुए हैं जो उनका लेकर नैवेद्य के अलावे तथ में कर गोडनिकिस अकिस थपि हमें अग्नि में आहुति डालो, अग्नि में डाल देते त्रिपुटे बलधाय मंदिर अग्नि होती वही चढ़ाते अग्नि तम कर तुम्हारा थपि ना आ मारा कर तुम्हारा मत दी तुम्हारा अथ फल सारने तो करे मारा आरती हज तैयारी। अकिस थालस मज अनकन थवन बे थाल मज तुलियो बत फलियन अत रलो सोरे। अपने देवताओं के लिए बलि रूप में चावल के लुक में अग्नि के दाईं ओर कुशा दर्भ बिछाकर प्रदान करें। बिछाई हुई कुशा पर दाएं से बाएं से दक्षिणे नीचे उसे आरंभ कर ऊपर तक पंक्ति में तीन तीन लुक में रखे हुए पढ़ना। ये कुल 36 लुक में रखने होते हैं। गोडकुई लुक वुचो ताय नमः उपतख्याय तख्याय नमः उपतख्याय नमः अंबाय नमः नमस्ते दुलाय नमस्ते नमामे नमस्ते मदयन्ते नमासे नमस्ते वर्षयांते नाम से नमस्ते नंदिनी नमस्ते सुभगे नमस्ते सुभलानी नमस्ते भद्र क्रीटिये नमस्ते श्रिये हर्णिकेशमे नमस्ते वनस्पतिभ्यो नमस्ते धर्माय नमस्ते धर्माय नमः अधर्माय नमः मृत्युभ्यो नमः मुरद्भ्यो नमः वर्णाय नमः विष्णाय नमः वैष्णव नमः भूतभ्यो नमः इंद्राय नमः इंद्रपुरुषाभ्यो नमः यमाय नमः यम पुरुषभ्यो नमः ओम सोमाय नमः सोम पुरुषभ्यो नमः वर्णाय नमः वर्ण पुरुषभ्यो नमः ब्राह्मणे नमः ब्रह्म पुरुषभ्यो नमः आकाशे नमः दिवचनाय नमः भूतप्रियाय नमः भक्तिधरा दूत्य नमः ओम तखिदे षष्ठ समस्त देवता अनम नमः। अब इन 36 लुकमों पर थोड़ा सा जल छिड़कते हुए पड़े। तख्याभ्या पुष्टमित्रशाम देवताभ्या आचमनम नमः। इसी प्रकार भूमंडल में वर्तमान सब भूतगणों को अपना अपना भोग देकर अब सब पितृवर्ण को भी तृप्त करना उचित है। इसलिए सर्वप्रथम अब खोवरियों करो अपसेविना बाएं यज्ञोपवीत करके धारण करके फिर अनकनों के नीचे अपनी दाईं ओर दर्भ के कुछ तिनके जिनका सिर दक्षिण की ओर हो भूमि पर बिछाए, उन पर तिल मिश्रण जल तिलोदक करने के बाद कहकर छिड़काए। तथ अंदर गछ आसुन दूध दही तिल पानी शहद और घी से मिश्रित अन्न तैयार करें, पर दीप और धूप जलता रहे। इसे अष्टांग अन्न कहते हैं। वाम जनु भूमो निदानम अपनी बाईं टांग को घुटनों को जमीन पर रखते और उसी अष्टांग अन्न से एक लुकमा उठाकर कुशा पर रखते हुए पढ़े। देवताए पितृ च मुह योग्य च एच च द्वयम नमः स्वधा च स्वाहा च विनायमते भव देव। तत् ये मंत्र पढ़े। ओम तत्सत ब्रह्मा आवत तथो मासिक पक्ष तथो वारा वारसनाम पितरे पिताजी का नाम गोत्र के नाम साथ दिवान। کنہِ کن تھاوان چھِ یِتھے پٲٹھۍ۔ दादाजी का नाम जितना भी है, परदादा का नाम जितने भी, पितामह का नाम, पिता का, सबके नामों का डालना इस पर पड़ता है। समस्त माता पिता, अगर किसी को कुछ प्रकार की कोई जानकारी नहीं होगी इस प्रकार, चाहे और पितृगण के नाम गोत्र लेकर अपने भी अन्न के तट कर दिए थे। बाकी अगर अन्न बचा हुआ हो, अन्न कन के पास ही डाले। साथ ही ये मंत्र पढ़े ज़रूर। समस्त माता पितृभ्या दादुभ्या पितरे अन्न कन पर तिलक लगाते, लगाओ तिलक इसके ऊपर। अब इसमें फल मूल शलमूल जो भी आपने रखा होगा वो रखो इसके ऊपर। कच्चा चावल, साथ में कच्ची सब्जी साथ में रखना। फल मूल की अनार, सीजन का फल, खीरा, मूली पत्ते वाली, बखबूस फल मूल बलि नैवेद्यम अन्नम सदा। फिर तिलक शहद मिलाकर आचमन देना, उसमें आगे पीछे डालिए। अंत में दूध, दही, शहद, चावल और तिलक मिलाकर जल में सब में तर्पण करते हुए पढ़े। समस्त माता पितृभ्या हिमपानम सदा, क्षीरपानम सदा, मधुपानम सदा, तिलोदकम सदा, वदक तर्पणम सदा, हिमम हिमम रजतम तो रजतम। बाई बाजू में एक रुपये धारण करके छह ऋतुओं का नाम लेकर वसंताय नमः, ग्रीष्माय नमः, वर्षाभ्यो नमः, शरदे नमः, हेमंताय नमः, शिशिराय नमः, षट ऋतुभ्यो नमः और तर्पण करे। फिर एक लुकमा अग्नि के उनिष्ठ कोने में स्वाहा डाले कहकर अग्नि में डाले। फिर हाथ साफ करके प्रणाम प्राणायाम करे। अंत में अग्नि को विसर्जन इस तरह करना है। प्रीत पात्र से अग्नि को विष्णु से 3 बार जल के छिड़क देते हुए पड़े। ऋत्वाय समस्त विश्वाद्य सत्यम विश्वाद्य ऋतम स्वाद्य विश्वाद्य। साथ ही अग्नि के चारों ओर डाले हुए दर्भ के उठाए, उन दर्भ के टुकड़ों को उठा के ये 3 बार अग्नि में डालते हुए डाले। अग्नि में डाले और हाथ जोड़कर अग्नि देवता के आशीर्वाद मांगते हुए पढ़े। धर्म देह धर्म देह पुत्र पुत्र आचार्य सोर्य सर्व देह में देतम वहम भक्त्यम देह शतम देह सुखम देह सुमंताम गच्छ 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 बृहन्ते महिषनम यत्र देवतालभ्या सर्वे तत्र गच्छम हता सातम। अंत में टीजू से मैं कहकर अग्नि की डाल दोनों हाथों से अपने आप को संभाल लेना है। बुझ वन तुम त्रेम थाल सह कर त्रेम थाल रटो अत मज करता वह इसमें से अन्न के 7 टुकड़े बनाओ। इनमें अपना अपना नाम पढ़ना पड़ेगा। भगवते वासुदेवाय अन्नम समर्पयामि, भगवते भवाय अन्नम समर्पयामि, भगवते विनायकाय अन्नम समर्पयामि, हिमांसा सूर्याय अन्नम समर्पयामि, इष्ट देवी भगवते अन्नम समर्पयामि, शारिका रागिनी ज्वाला 6 7 के इष्ट देवी को समर्पयामि नमः। यसी यस्मिन् निवसते क्षेत्र क्षेत्रपाल समस्ते तस्मिन् क्षेत्रपाले बलं पीनं सत्यते या क्षेत्रपते अन्नं नमः रम राजपते अन्नं नमः अन्नं नमः सर्वावर पौडो पुष्पजम ददातो। ये दोनों भाग क्षेत्रपाल में डाले। धरती पर अन्न जो भी तिलक देना है। गौराय नमः अपसेविन सविदाय अपसेविन पुष्पाय वरणाय नमः सुन। अब मारा ये कर तुम्हारा पूर्ण होती हुई जितना हमारा सारी पन पन अपने जो भी परिजन वहाँ पर है, इनको दे दो, ये अच्छ दे दो सबको। तो करो शुरू। पहला ही पहला पढ़ना है। ददाटेष्टाम्बूगां ख्यपुयतिरपोहति व्यपुधो यः व्याधीन् व्याधीन् शमयति स्वकाने प्रतुनटे हठादन्तर्दोकं दलयति विनिष्ठेति विरहं सुकृजाता देवी क्यों नर्वन्दति कुरुते अजानन्तो यान्ते खेमौषमयो। तीसरा मनीषा श्रियंचो, चौथा पिता माता भ्राता, पांचवा शिवस्तम शक्त्यस्तम, पांचवा छवा असंख्यां प्राचीने, सतवां तदैन्यापानीभ्याम अभयवर्धो, ऊठम सुधा सिंदूर सुरवीर। ये पूरे करने सारे। मैं छोटा छोटा बोल देता हूँ, इसके हेड बोल रहा हूँ। भवाने त्वं दासी मयि दृष्टं सुकर्णा इति स्तोत्रं वाचं कथमिति भवाने त्वमित्या तदैव त्वं तस्मै निशायो पदवी मुकुन्द ब्रह्मेन्द्र स्फुटमुखनीराजति पदम्। शब्द ब्रह्म स्वस्थ है दिव्य दूसरा सहायका सर्वे तीसरा न जान विधानम तव चरणयो पृथ्वीना पुत्रास्ते जनन बो वासंत सरम परदेशा करतो मारे सार करी मारे खड्यावर आशाव्रतम ते अतिभाषाव्रतं वशिष्कृतं वशिष्ठकृतं च न युक्तं त्वकृतं च यज्ञरक्तं कर्मणो यचे हीन घनराष्ट्रे प्रभितम कल्प्यन स्वाहा। अब हाथों में लिया हुआ अति फल जौ तिलक अति की आहुति अग्निकुंड में डालें। इसके पश्चात गुरु जी आपका त्रायशम करेगा, अग्नि से तिलक लगाएगा। अब इसके बाद अब कलश का विसर्जन। हाथ में दो दर्भ कांड और अर्घ पुष्प रखकर और एक हाथ दूसरे हाथ पर रखकर जैसे कलश पूजा के समय रखा था, 3 बार पढ़िए। ओम भू वर्षम विसर्जनाय नमः, ओम भू वर्षम विसर्जनामे नमः, ओम भूर्भुवः विसर्जनामे नमः, ओम भूर्भुवः स्वाहा परशो विसर्जनामे नमः, ओम भूर्भुवः स्वाहा परशो विसर्जनामे नमः। भर्गो दिवस धीमहि प्रचोदयात्, ओम भूर्भुवः तस् भर्गो दिवस धीमहि प्रचोदयात्, ओम भूर्भुवः तस् भर्गो दिवस धीमहि प्रचोदयात्। सूर्यकर्णाय वेदमहे बाणरत्नाय धीमहि तनो शारिका ज्वाला राज्ञा दुर्गा प्रचोदयात्। ओम तत्सत ब्रह्मादि तावत् महागणपति कुमार श्री सरस्वती लक्ष्मी विश्वकर्मी द्वादश्याम प्रजापति ब्राह्मण काल देवताभ्याम ब्रह्म विष्णु देवताभ्याम शरणगता वत्सल श्री देवी गणपति कलशमंडल देवता याग देवता हरकादि वटकादि आत्मव्यापार निवारणार्थम श्री देवी संतुष्टार्थम गणपति कलश देवता क्षेत्रपाल देवता अक्षरतनम संपूर्ण अस्तु एवं अस्तु। पानी से तर्पण देना। एवताभ्यो देवताभ्यो युद्धकर नमः उदकुरु कर्मणम। कलश पर पूर्ण चढ़ाओ। आज्ञानाथ यात्रा श्री भगवान के नमः अपन शरणु में सर्व सर्व शरणु में रक्ष्मण शरणागत। क्षेत्रपाल को केवल अर्घ डालना चढ़ा। दैमिकम मम क्षेत्र से सूक्ष्म दख गोपाताल ठीक समस्ता तुष्टा यातुम सर्व पदगम। कलशम पर फिर पुष्प डालना। आवाहन नैजाना नैजाना विसर्जनम पूजा भाग्यम न जाना में क्षमता परमेश्वरी। अष्टांग प्रणाम करना है। आन व्याम चान व्याम पान व्याम शरसा वर्षा मनसा वर्षा ज्योति नमस्कार कुरु में सीधे हाथ पर रखकर उस पर पानी का तर्पण करें। नमो ब्राह्मणी नमो अस्तवे नमो पृथ्वी नमो औषधिभ्या नमो वाचय नमो वनस्पते नमो विश्वते प्रयत को नो मे इते तस्मेव देवतां समाव्यनं साष्टितां सामाजे सकलोत्तां और अष्टोने या एवं देवाने महत्व आदित। कलश से मार्जन लेना। गो कलश लाओ। वध कलशम उपनीदाय सुवस्तामे वाचा इति। फिर अमे गागर मज पाहन कुन मज दियो सानी लव। उत्तिष्ठ ब्रह्मस्ते देवा तस्मिन् मे उपदष्ट मार्ता साधानौ इंद्र प्रकाश बहु संतम आर्या माता विश्वते विश्वामान्यतां विसर्जे विदिते तनुषां सहस्रक्षो गोत्रे मितिस्ते बाहु आस्तु अस्मासु देवे दिवापा देवते ये ते अर्पिते देवतानां परतानो राजस्य देवे आचार्यतं देवेन अर्थ पृथिव्या स्वर्गे भी रक्षा च न आद्य ब्राह्मण देवा। कल से प्रसाद अखरोट ब्राह्मण के हाथ से यजमान को देना और जो वहाँ पर उपस्थित भक्तजन हो। समाप्त।